य इदं प्रपठे नित्यं दुर्गानामशताष्टकम् नासाध्यं विद्यते देवि त्रिषु लोकेषु पार्वती धनं धान्यं सतं जायां हयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीम् कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत्परया भक्त्या पठेन्नामशताष्टकम् तस्य सिद्धिर्भवेद्देवि सर्वैश्वरवरैरपि राजानो दासतां यान्ति राज्यश्रिगमवाप्नुयात् गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्ययन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः भौमावास्यानिशामग्रे चन्दे शतभिषाङ्गते विलिख्य प्रपठे स्तोत्रम् स भवेत् सम्पदां पदम् श्रीजगदम्बार्पणमस्तु।